गुरुरेव गतिर्गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोः मतिरस्ति गुरौ मम पाहि गुरो सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। तदेव मम प्रार्थना किञ्चित् लघु एव भवति। सर्वे नमस्कारः महोदय। इदानीं अस्माकं कक्षा इदानीं लघु एव अस्ति। अहं मम परिचयं ददामि, तदनन्तरं सर्वे परिचयं ददातु। परन्तु अहं चिन्तयामि जयकुमार महोदयस्य समयः किञ्चित् लघु एव अस्ति। भवान् आरम्भं करोति चेत् सम्यक् भवति महोदय। प्रायः केचन परिचयानि अहमपि श्रुत्वा अहं कानिचन वाक्यानि वदामि। धन्यवादः। आम् आम् चिन्ता नास्ति। आम् तु अत्र अहं किं वदामि इति अहं चिन्तितवती। अहं संस्कृतं कुत्र किमर्थम् आरम्भं कृतवती इति अहं वदामि चेत् अहं न चिन्तितवती संस्कृतं पठनीयं संस्कृतं ज्ञातव्यम् इति कदापि न चिन्तितवती। अहं गणितविषये बहु आसक्तिः आसीत् मम आसक्तिः। अहं फिजिक्स् पठितवती MS फिजिक्स् कृतवती। परन्तु संस्कृतम् इति एकम् अस्ति, तदपि पठनीयम् इति कदापि न आसीत्। मम माता पठितुम् इष्टवती। सा संस्कृतभारत्याः प्रवेशपरीक्षां सा पञ्चीकरणं कृतवती। परन्तु दुर्भाग्यम् आसीत्, तस्याः मृत्युः अभवत्। तदनन्तरम् अहं चिन्तितवती तस्याः कृते अहम् आरम्भं करोमि, किं भवति तत्र कथम् अस्ति इति अहमपि पश्यामि इति अहं चिन्तितवती। तु अहम् आरम्भं कृतवती। तदनन्तरम् अहं दृष्टवती विशालम् अस्ति संस्कृतम् इति तदनन्तरम् अहं दृष्टवती। गणितं बहु इच्छामि अहं तत्समयम् अहं इन्स्टिट्यूट् फॉर द एडवांसमेंट ऑफ वैदिक मैथमेटिक्स् इति एकम् इन्स्टिट्यूट् अस्ति, तत्र अहं पञ्चीकरणं कृतवती। तत्र कः आरम्भं कृतवान् इति सः एकः लण्डन् एकः महोदयः अस्ति, जेम्स् ग्लोवर् इति, भारतीयः नास्ति। सः सूत्राणि पाठयति। अहं न जानामि, अहं भारतीयः अस्मि, मम ज्ञानम् एव नास्ति। सः कथं वदनीयं सूत्राणि तत्सर्वं सः पाठयति, इदानीमपि पाठयति। सः सूत्राणि भारतीतीर्थः इति महापुरुषः आसीत्। सः वैदिक मैथमेटिक्स् इति पुस्तकं रचितवान्, तेन एव रचितपुस्तकम् अस्ति। तत्र केवलं 30 तादृशं सूत्राणि सन्ति। अन्यानि सर्वे सन्ति, परन्तु तस्य पुस्तकम् इदानीं न मिलति इति श्रुतवती। परन्तु तानि 30 एव सूत्राणि उपयुज्य अडिशन्, सब्ट्राक्शन्, मल्टिप्लिकेशन्, डिविजन्, ततः आरम्भं कृत्वा क्याल्कुलस्, ट्रिग्नोमेट्री, जियोमेट्री सर्वत्र उपयोगं कर्तुं शक्नुमः। अहं सूत्राणि प्रथमम् एकं सूत्रमेव अहं दृष्टवती पूर्वे। तत्र एकाधिकेन पूर्वेण इति एकं सूत्रं तत्र लिखितम् अस्ति, any number ending in 5 you can square it, okay, using this sutram. All you have to do is एकाधिकेन पूर्वेण, पूर्वं किमपि डिजिट् अस्ति चेत् तस्य एकम् अधिकं कृत्वा तदनन्तरं कार्यं करणीयम् इति। यदि पुस्तकं मध्ये पश्यन्ति सर्वे, तत्र उदाहरणं दत्तमस्ति कथम् उपयोगं करणीयम् इति। तत्र for this squaring, then there is for fractions, then there is for सर्वत्र उपयोगं कर्तुं शक्नुमः। अनन्तरम् एषः जेम्स् ग्लोवर् महापुरुषः अस्ति, सः अपि किञ्चित् he is written about 30-40 papers on this IAVM,
एंड तत्र सूत्राणि उपयुज्य द्वैतम् अद्वैतं तत्र किम् अस्ति सादृशमपि सर्वत्र सर्वं लिखितवान् अस्ति। अहं तु किमपि न जानामि। प्रथमं तु प्रवेश पाठ्यक्रमान् पठामि इति अहम् आरम्भं कृतवती। तो तत्र किञ्चित् दृष्ट्वा केवलं अभ्यासं दृष्टवती। RSS पुस्तके अस्ति खलु, तत्र रिक्तस्थानि पूरयतु इति। रिक्तस्थानि इति अस्ति। मम यदा अहं बाल्यकाले अहं कुत्र एकम् अपार्ट्मेण्ट्स् मध्ये अहं वसितवती। तत्र अन्तरिक्ष अपार्ट्मेण्ट्स् इति आसीत्। सो रिक्तस्थानानि पूरयन्तु इति अस्ति खलु तत्र रिक्तस्थानानि। तदनन्तरम् अहम् एव दृष्टवती अन्तः रिक्षः तदेव स्पेस् इति अस्ति। रिक्तः केवलं तदेव अहं दृष्ट्वा किञ्चित् अधिकतया अहं चिन्तयित्वा अन्तरिक्षतः अहं आगतवती। तो कुतः कुत्र गन्तुं शक्नुमः इति संस्कृतम् उपयुज्य किञ्चित् वयं चिन्तयितुमेव न शक्नुमः। बहवः विषयाः सन्ति, विशालः अस्ति। सम्भाषणं कर्तुं बहवः जनाः इच्छन्ति, तत्तु आवश्यकमेव। प्रयत्नं कृत्वा अस्माकं सम्भाषणमपि आगच्छति, अस्माकं चिन्तन शक्तिः अपि बहु सम्यक् भवति। लॉजिकल स्किल्स, एनालिटिकल स्किल्स तत् सर्वम् अहं दृष्टवती। तदनन्तरमेव अहं किञ्चित् अधिकतया पठित्वा इदानीम् अहं परीक्षां समापितवती। शिक्षायाः कृते अपि इदानीं पठनं समापितवती, परन्तु तत्र विषयाः तु विशालाः एव। अभ्यासं बहु आवश्यकं। तो अहं चिन्तितवती अत्र भवन्तः सर्वे आगच्छन्ति, सर्वे वयं मिलित्वा परिचयाः पाठ्यक्रमाः सर्वे दृढं कृत्वा अग्रे गच्छामः सर्वे मिलित्वा, तदेव अहं चिन्तितवती। अहं बहु अधिकतया उक्तवती इति अहं चिन्तयामि। इदानीं सर्वे स्वपरिचयं ददतु। सर्वेभ्यः नमस्कारः, स्वागतं च। अहं बहु उत्साहेन भवन्तः सर्वेषां सर्वैः सह पठितुं पाठयितुं बहु सिद्धा अस्मि। इदानीं महोदय जयकुमार महोदय, अन्याः सर्वे परिचयं दातुं शक्नुवन्ति वा? भवान् एव वदतु। यदा भवतः समयः नास्ति चेत् भवान् एव आगत्य वदतु कृपया। प्रायः अहं 3 परिचयान् शृणोमि, अनन्तरम् आम्, चिन्ता नास्ति। धन्यवादः महोदय। अत्र भानुमहोदय अस्ति, अखिला महोदय अस्ति, प्रीति महोदय अस्ति। ते सर्वे तु सहशिक्षिकाः, अभ्यासम् अपि कुर्वन्ति भवन्तः सर्वे। इदानीं राजश्री महोदय, भवती आरम्भं करोतु कृपया। भवत्याः परिचयं किमर्थं संस्कृतं, किं चिन्तयित्वा संस्कृतं, तादृशं भवती कुत्र निवसति सर्वे वदतु। नमस्कारः, अहं राजश्री। अहं कोलकाता नगरे वसामि। अहं गृहिणी अस्मि। मया संस्कृते इंट्रेस्ट, श्लोकं पठितुं बहु इच्छा अस्ति। तस्य श्लोकायाः अर्थं ज्ञात्वा श्लोकं पठितुं बहु इच्छा अस्ति। सो संस्कृतं पठितुम् अहं आरम्भं कृतवती। सो दट् इस् मै इण्ट्रेस्ट्। बहु सम्यक्। भवती प्रवेशपरीक्षा दत्तवती वा? प्रवेश दत्तवती संस्कृतभारत्याः। बहु सम्यक्, बहु सम्यक्। तत् प्रवेशायाः कृते भवती किमपि कक्षायां योजितवती वा, नो चेत् स्वपठनं कृतवती वा? स्वपठनं
भारतीय विद्या भवन तस्याः शिक्षिकाः कोलकाता नगरे अत्र कक्षा used to run, so I used to participate there. Then COVID samaye everything stopped, so little bit I took support there, then rest I did on my own. I'm sorry for a little bit of out of touch with Sanskrit. क्षम्यताम् एव मास्तु, मिश्रणं कृत्वा कृत्वा मध्ये मध्ये किमपि संस्कृत पदं योजयित्वा वदतु, चिन्ता नास्ति। मम संस्कृतम् अपि बहु सम्यक् नास्ति, तादृशं नास्ति, चिन्ता नास्ति। केवलं प्रयत्नमेव आवश्यकं खलु, चिन्ता नास्ति, बहु सम्यक् वदति भवती। भवत्याः बाल्यकालतः श्लोकानां मध्ये आसक्तिः अस्ति वा? न, श्लोकेषु मध्ये मम अपि नास्ति तदेव। कदा आरम्भम् अभवत्? आरम्भं बाल्यसमयतः किञ्चित् किञ्चित् गृहे जो पठितवन्ति, ओके, नाट् मच् इण्ट्रेस्ट्। नौ तस्य श्लोकाः अर्थं ज्ञात्वा पठितुं नौ I'm interested. इदानीं इच्छामि। आम्, अवगतम्। अग्रे यदा वयं किञ्चित् when we grow older, तत्र आसक्तिः अधिकं भवति अस्माकं संस्कृतेः कथं भवति इति। आम्, अवगतम्। समयः अपि अस्ति, तत् समये गृहे बालकाः अन्य रेस्पान्सिबिलिटीस् अपि आसीत्। So now I have time. इदानीं भवती किं करोति कलकत्ता मध्ये? Nothing. गृहिणी। Nothing इति न मास्तु, गृहिणी इत्युक्ते बहूनि कार्याणि सन्ति। आम्, सम्यक्, बहु सम्यक्, धन्यवादः महोदय। प्रिया महोदय, भवती वदति वा? नमस्कारः। नमस्ते सर्वेभ्यः। अहं प्रिया, अहं केनडा देशे वसामि। अहं वित्तकोशे कार्यं करोमि। सस्यं 3 इदानीम् अभवत्। भगवद्गीता पठितुम् इच्छामि, अतः संस्कृतं कक्षायां योजितवती। भगवद्गीतां पठितुम् इच्छति, तत् आसक्तिः कुतः आरम्भम् अभवत्? महाभारतं, कृष्णलीलातः तादृशं वा, नो चेत् अन्यत् किमपि? गुरुसामीप्यं। सम्यक्, बहु सम्यक्, धन्यवादः। केनडा देशे कुत्र वसति भवती? अहं मिसिसागा नगरे वसामि। न जानामि, अहं केवलं अहं US मध्ये वसितवती आसीत्, परन्तु इदानीं कुत्र वसति भवती? अहम् इदानीम् आस्ट्रेलिया देशे वसामि, सिड्नी नगरपार्श्वे। तदेव, धन्यवादः महोदय। आम्, धन्यवादः। इदानीं विजया महोदय, महोदय भवान् वदति वा? नमस्ते। नमस्ते सर्वेभ्यः। मम नाम विजयसुन्दरः। अहं चेन्नैनगरे वसामि। गतवर्षे अहं प्रवेशपरीक्षाम् आदि, and thanks to Arshasiva Kendra and Banu Mahodaya for their support and motivation and encouragement. I've been able to pass the exam. I must say that it is Banu Mahodiya's constant motivation, and whenever I was lagging behind in my homework or anything, his encouraging statement always has been Chinta Namastu. So that kept me going. So if I am here today in the Lata session, means it's his motivation and encouragement. I look forward to continue with my Sanskrit learning. My interest in learning Sanskrit is basically for the to recite
slokas and mantras perfectly. I had learned, Rudram, Chamakam, and many suttas, and I started with learning Rigvedam, but then in the last 2 years, because of this COVID, this thing, I couldn't continue. So now I have, started, learning Rigvedam, and I found that Rigvedam, most of the texts are only in Sanskrit. So that's one reason that I am, interested to continue with the Sanskrit learning. Secondly, whenever I sit with the Bhagavad Gita class with Jaykumar ji, so I make an constant efforts to listen to or look at the Sanskrit version only than English or Tamil version. The same way in the slokas and other things also, I am now making constant efforts to look at the Sanskrit version so that I can improve on this. So, धन्यवादः. भवान् यदि बहवः श्लोकाः जानाति चेत् तो भवतः बुद्ध्यां शब्दकोशः विशालः भवति. वोकाब्युलरि खलु? Yes. Yep. मम वोकाब्युलरि किञ्चित् न्यूनमेव अस्ति, तु भवान् तत्र किञ्चित् योजयतु. बहु सम्यक्. धन्यवादः. जयकुमार महोदय, भवान्. नमस्कारः सर्वेभ्यः. श्रूयते वा? सर्वेभ्यः पुनः एकवारं आह्वानं करोमि. सर्वे शास्त्रं पठितुम् इच्छन्ति इति मया श्रुतम्. अत्र निश्चयेन शास्त्रपठनार्थं संस्कृतज्ञानम् आवश्यकमेव. नो चेत् शास्त्रस्य अनुवादान् एव पठित्वा शास्त्रस्य ज्ञानं तत्र क्लेशः अस्ति. किमर्थम् इति उदाहरणं ददामि. चेन्नै नगरे एकः सेतुः अस्ति, ब्रिड्ज्. देयर इस् अ ब्रिड्ज् इन् चेन्नै. तस्य नाम बार्बर्स् ब्रिड्ज्. बार्बर्स् ब्रिड्ज्. विजयसुन्दरं महोदय जानाति. कथम् एतत् बार्बर्स् ब्रिड्ज् इत्युक्ते कोऽपि न जानाति, किन्तु किञ्चित् तत्र काचन चर्चा अभवत्. हैमिल्टन् इति एकः पुरुषः आसीत्, प्रायः 200 वर्षपूर्वं वा 300 वर्षपूर्वं वा. तस्य नेतृत्वे एषः सेतुः तत्र निर्मीयते. हैमिल्टन्स् ब्रिड्ज्. हैमिल्टन्स् ब्रिड्ज्. Hamilton's Bridge, Ambattan Bridge, Ambattan Tamil भाषे Ambattan इत्युक्ते बार्बर्. अतः अत्र बार्बर्स् ब्रिड्ज् इति वदन्ति सर्वे. पश्यतु, एतद् हास्यकरम् अस्ति, किन्तु अस्माकं शास्त्रविषये अपि एवमेव अनेके अनुवादाः एवमेव सन्ति. उदाहरणं ददामि. अनुभवः इति एकः शब्दः अस्ति. अनुभवः इत्युक्ते किम्? अनुभवः इत्युक्ते एक्स्पीरियन्स्. प्रायः केचन वदन्ति मम अनुभवः एवम् अस्ति, सस्यं कक्षा बहु सम्यक् आसीत्, अतः अहं पुनः एकवारम् अत्र नियोजितवान् लता कक्षा प्रति इति अनुभवः. प्रातः काले मम अनुभवः अस्ति. किं? सूर्यस्य उदयः भवति. अत्र इदानीं समयः कः? प्रायः 7:00 अस्ति. भारतदेशे सूर्यस्य उदयः अस्ति. सूर्यः तत्र दृश्यते अपि. अनुभवः, एक्स्पीरियन्स्. I have the experience of sunrise. अस्ति खलु? किन्तु
सूर्यः उदेति वा? सूर्यः उदेति वा? सूर्यः न उदेति इति वयम् अस्माभिः पठितं विद्यालये, महाविद्यालये अपि पठितं। प्लानेटरी सिस्टम इत्यादि पठित्वा ओ सूर्यः न उदेति, यद्यपि सूर्यः न उदेति तथापि मम अनुभवः एवम् अस्ति, सूर्यस्य उदयः भवति इति अनुभवः। इत्युक्ते किं? तत्र experience is not a pramana. Not a pramana. Based on experience, I can't really tell what the truth is. In fact, experience is not enough to tell us the truth. This is the example. Atreva udaharanam asti. Just because we have the experience of something, it doesn't mean it is the truth. It is a starting point of inquiry. Charcham kartum arabdha vishaya eva asti anubhavaha. You can say I have a data point. Sun is rising. Data point. My experience is that the sun is rising. Suryasya udaya bhavati vanama iti tu uktam tatra Suryaha sthita eva asti. Agaha asti. With respect to earth anyway, agaha. Ityukte na gachyati, na sarati. Astu. Anubhava iti shabdasya arthaha kaha? आत्मानुभवः इत्यादि इत्यादि विषयाः सन्ति अस्माकं शास्त्रे, वेदान्तशास्त्रे। आत्मानुभवः इत्युक्ते किं? ट्रान्स्लेशन्, एक्सपीरियन्स् आफ् आत्मा खलु? यूसिंग द पॉपुलर मीनिंग ऑफ द वर्ड अनुभवः, एक्सपीरियन्स्, आत्मानुभवः इत्युक्ते एक्सपीरियन्स् आफ् आत्मा। किन्तु तत्र भवः, भू धातु, भवति, भवति exists, anubhavaha, my knowledge is in keeping with what is true, what exists, iti anubhava shabdasya. What is my experience about myself? Aham sukhi, aham dukhi, aham martyaha, I am a mortal, ityadi vishyaः santi अस्मान् प्रति अस्माकं निर्णयः, well entrenched conclusion, निर्णयः अस्ति, I am a mortal. किन्तु शास्त्रं तु तद् न वदति। शास्त्रं वदति किम्? अस्माकं देहः तु मर्त्यः एव, देहः तु पतति, काले पतति, किन्तु आत्मा अजः अस्ति, अनादिः, अनंतम, पूर्णः, अमर्त्यः, अविनाशी खलु? एवं चेत् my experience about myself is opposite of what the shastram says. So anubhavaha tasya arthasya yathartham kim ityukte, yathartham ityukte kim? The meaning as it should be understood versus the meaning that I have concluded. I think I know. I think I know it, but really I don't know. Anubhava. So, knowing something exactly as it should be known. Anubhava. That means I can't use the word Anubhava for sunrise itself, because sunrise is not truth. But it has got become used as experience. Kimartham? Translations. Anubhava, experience, Anubhava, experience. But experience is not even a praman. Shastrameva praman. Asmakam. Atma Vishaye, Brahma Vishaye, Jiveshwara, Aikya Vishaye. Kalu. Avagatam va? Avagachanti va sarve? Ataha. Atra, we have to regain all these things. So I tell people, first we have to unlearn. We have to unlearn. Apatanam, anantarameva patanam. Apatanam kritva, patanam karotu. Kintu, patanat, patanas kale, apatanam api bhavati. Ataha, both happen at the same time.
We have to decolonize ourselves. This is what is colonization. We have forgotten our home thing. Having learned something that somebody said who is not really understood, they don't even know what ahimsa is. They don't know what ahimsa is. They try to translate our text. How? Atra eva asmin deshe eva ahimsa paramo dharmah iti uktah. Janaha tyajanti jivanam tyaktva kimartam ahimsa paramo dharmah. Kimapi kechana vishayan na khadanti eva te. Tadrishaha janaha atra eva dharmakshetre karma bhumyam eva vasanti. Taha aham santuष्टः अस्मि. भवन्तः सर्वे अत्र आगत्य संस्कृतं पठितुम् अत्र अनुराधा भगिनी अस्ति, अनुराधा आनंद इति। सा अपि पर्ड्यू महाविद्यालये पठितवती। अतः अहं तत् श्रुत्वा अहं बहु सन्तुष्टः अभवम्। प्रायः 2005-06-07 तत्र तदा वा सा अपि संस्कृत प्रिया अस्ति। सा सम्यक् पाठितवती इति तु निश्चयम् अस्ति। अतः मिलित्वा पठन्तु। अत्र एकः विषयः अस्ति। ऑनलाइन माध्यमे तु सर्वान् वीडियोस् सर्वे चित्र मुद्रिकाः जालपुटे भवन्ति एव। You can always not attend a class and catch up. Always. किन्तु तत्र क्लेशः अस्ति। चिन्तयतु, most people are multitasking. अस्मिन् कालस्य नाम अस्ति कलियुगः। कलियुगः। अस्माकं पूर्वजाः उक्तवन्तः कलियुगे सर्वाणि वस्तूनि प्राप्नुमः। सर्वाणि वस्तूनि यत्किमपि अस्तु, भारतदेशे वा यत्र कुत्रापि गच्छतु, सर्वाणि वस्तूनि प्राप्नुमः। किन्तु एकः एव वस्तु न प्राप्नुमः। किं तत्? कालः, वेला, समयः। समयः नास्ति एव। अतः I will catch up इति वदति चेत् चिन्तयतु, समयः प्राप्नुमः वा प्राप्स्यामि वा? Most likely it will be very difficult to catch up. Even though video is waiting, 1.5 hour class, where is the time to see a 1.5 hour video? 5-minute WhatsApp video somebody sent you. Can you watch 5 minutes WhatsApp video? No chance. 5 minutes is too much. 30 seconds, 20 seconds I can handle. 5-minute video. Is there time to watch 5-minute video? Ataha, so chittayatu, I'm not scaring you, but of course, but since we are all interested, we will not be in the trap. But it can be a trap. I've seen a lot of people got trapped by that idea. I will always catch up. And I will always catch up. Will come to bite you. Aham purvam ekavaram सौम्यायाः शिक्षा कक्षायां योजितवान्। तत्र मास 4 वा 5 मासाः अनन्तरं सा एकमासं न आगतवती। अनन्तरं सप्ताहे कक्षाद्वयं स्थापितवती। We will have a makeup class. I could not attend the makeup class. We are not time. My days packed, and suddenly somebody says one more class, 1.5 hours. I have to remove something. Only then I can attend the 1.5 hour class. And I missed one class, and then I barely tried to catch up. Missed a second class. That's it, finished. After that, I could not follow. She's going at the speed. Rajdhani Express even saw. She's going at a fast pace. I think how many of you know Soumya? No, exactly. So that. I don't want any of that to happen to us. So, कृपया साहाय्यं स्वीकरोतु। अत्र अनेके सेवकाः सन्ति आश्रयसेवा केन्द्रे। ते साहाय्यं कुर्वन्ति। गृहकार्यं करणं ऋते. Don't ask them to do your homework. That you don't do, but you anything else you can ask. Okay. अस्तु, धन्यवादः भगिनी अनुराधा भगिनी। सर्वेभ्यः नमस्काराः।
अस्माकं सरस्वती देव्यां प्रार्थ्य अहं विरमामि। धन्यवादः। धन्यवादः महोदय, धन्यवादः, बहु सम्यक् आसीत् श्रुत्वा। भानु महोदय नमस्ते। भानु महोदय अस्माकं लता कक्ष्या थर्स्डे वा गुरुवासरे चालयति, प्रति गुरुवासरे। तो यदि शनिवासरे न आगन्तुं शक्नुवन्ति चेत् कृपया अन्यस्मिन् दिने गत्वा शृणोतु। सर्वत्र एकमेव पाठ्यक्रमः भवति। तो कृपया भानुमहोदय भवान् वदतु किञ्चित्। यथा जयकुमार महोदयेन उक्तं, गृहकार्यम् अत्यन्तम् आवश्यकम् अस्ति। गृहकार्यस्य करणम् अत्यन्तम् आवश्यकम् अस्ति। अन्ये संस्थाः अपि सन्ति यत्र संस्कृतं पाठ्यते, परन्तु अस्माभिः संस्थायाः प्रत्येकता अस्ति गृहकार्यस्य प्रतिवारं दानम्, अपि च तस्य ग्रेडिङ्ग् अपि सन्ति, ग्रेडिङ्ग् अपि अस्ति। तद्वारा बहूनि विषयानि मनसि स्थापयति। उदाहरणार्थं यदि वयं अद्य प्रथमवारं ऋकारान्त पुल्लिङ्गशब्दस्य विषये कक्षायां पठितवन्तः, परन्तु ऋकारान्तशब्दः अकारान्त पुल्लिङ्गशब्दस्य मध्ये किञ्चित् भिन्नम् अस्ति। कथं मनसि स्थापनीयम्? एकं तु विभक्ति टेबल रटनं कृत्वा मनसि स्थापयितुं शक्नुमः, परन्तु मासानन्तरं मासद्वयानन्तरं मनसि गच्छति तत्। तु गृहकार्यरूपेण वाक्यानि निर्मायतु, नो चेत् वाक्यस्य मध्ये क्लेशः अस्ति चेत् तस्य रिमूव् करोतु इति भिन्न रूपे गृहकार्याणि सन्ति। तद्वारा किं भवति इत्युक्ते, without our knowledge only, that table will establish itself in our mind. We don't have to make any extra effort to that. And like that, we have many types of homeworks. And of course, kakshayam api bhinna abhyasaः santi. अतः वीडियो रिकार्डिंग तु अस्ति, परन्तु कक्षायाम् आगच्छन्तु, गृहकार्याणि कुर्वन्तु। धन्यवादः। धन्यवादः महोदय। प्रीति महोदय, भवती छात्रारूपेण अपि अस्ति, भवती शिक्षिकारूपेण अपि अस्ति। कृपया भवती अपि परिचयं ददातु। क्षम्यतां, पूर्वमेव करणीयम् आसीत्। एकनिमिषम्। अस्तु महोदय, वदतु। नमस्ते महोदय। अहं छात्रा एव, शिक्षिका न। अस्तु, मम नाम प्रीतिः। अहं कैलिफोर्निया राज्ये सैन् होसे नगरे वसामि। मम संस्कृतस्य परिचयः 3 वर्षेभ्यः पूर्वम् अभवत्। इदानीम् अहं संस्कृतभारत्याः केन्द्रे पाठयामि, बालकानां कृते पाठयामि, अपि च पठन्ती अस्मि, L3 पठन्ती अस्मि। आश केन्द्रस्य सस्यं कक्षा अपि अहं कृतवती, गतवर्षे कृतवती। तावदेव। धन्यवादः। भवत्याः आसक्तिः संस्कृते अस्ति। भवती संस्कृतम् उपयुज्य किं कर्तुम् इच्छति?
पाठयति तत्तु जानामि, परन्तु अन्यत्? अहं काव्यं लेखितुम् इच्छामि। ओ बहु सम्यक्, बहु बहु सम्यक्। किमपि लिखितवती अस्ति वा? न महोदय, तत् सर्वम् अहं न जानामि, परन्तु अहं बहूनि काव्यानि आङ्ग्लभाषायां 3 पुस्तकानि अहं लिखितवती। सत्यं? बहु परन्तु बाल्यकाले आमामां। तत् सर्वम् इदानीम् अहं इदानीं पठति चेत् मम बहु बहु हास्याः सन्ति, परन्तु अहं काव्यानि लेखितुम् इच्छामि। बहु सम्यक्। शास्त्रविषये सर्वम् अहं किमपि न जानामि महोदय, किमपि न जानामि। पुनः वदतु। शास्त्रविषये और श्लोकान् विषये सर्वं किमपि न जानामि। अहमपि तादृशमेव, परन्तु ज्ञातुम् इच्छामि, तत्तु अस्ति खलु, इच्छा अस्ति। आम् आम् इदानीं मम अहं किम् इति सर्वदा संस्कृत पुस्तकेन एव अहं निद्रां करोमि, पठामि। यदि अहं चलचित्रं दृश्यामि तत्रैव अहं काश्मीर फाइल्स् इति एकं चित्रम् अस्ति खलु, चलचित्रम्। अहम् अत्र अपि अहं मम परिचयपुस्तकं भवती यदा काश्मीर फाइल्स् शृणोति खलु, तत् अनुवादं कर्तुं प्रयत्नं करोतु। संस्कृतेन वदतु। यदा अहं स्नानं कर्तुं समयमस्ति खलु, तत्समयं यदा वृष्टिः न, यदा जलवृष्टिः अस्ति तत्समयम् अहं बहु उच्चैः संस्कृतेन किमपि वदामि। मम पतिः आगत्य पृच्छति, किं करोति भवती, बहिरागच्छतु इति। तादृशं बहवः अभ्यासस्य कृते बहुषु स्थानेषु कर्तुं शक्नुमः। तदेव भवती काश्मीर फाइल्स् तः कानिचन वाक्यानि नीत्वा कृपया अनुवादं करोतु अत्र। अस्तु, प्रयत्नं करोमि। क्षम्यतां सूर्यमहोदय, भवती सूर्यमहोदय अपि कदा चालयति कक्षा? महोदय भवती एव वदतु। शुक्रवासरे भवती वदतु। भवती सर्वेभ्यः नमस्कारः। मम नाम सूर्या। अहं कैलिफोर्निया राज्ये लास् क्याटोस् नगरे वसामि। मम परिचयः अस्माकं केन्द्रस्य गतवर्षे अभवत्। अहं मालती कक्षायां छात्रा आसम्। इदानीं शिक्षिकायाः दायित्वं स्वीकृतवती। अनन्तरम् अहं योगा शिक्षिका अपि भवितुम् आसक्तिः अस्ति। अनन्तरं बालान् पाठयामि, बालकेन्द्रे बालान् पाठयामि। तावदेव। धन्यवादः भगिनी। धन्यवादः महोदय, बहवः धन्यवादाः। तो तदेव कक्षा प्रचलति। कक्षा तु गुरुवासरे अस्ति, रविवासरे रविवासरे नास्ति। अनन्तरम् अखिला महोदय अपि अस्ति, क्षम्यताम्, अभ्यासवर्गः अपि भवति। वर्गद्वयम् अस्ति खलु भानुमहोदय? वर्गद्वयं भवति तत्र, मङ्गलवासरे गुरुवासरे। आम्, तु अखिला महोदय एकं वर्गं चालयति। महोदय भवती वदति वा? भवती कृपया परिचयं ददातु, कृपया वदतु। क्षम्यतां पूर्वमे। चिन्ता नास्ति महोदय। सर्वेभ्यः नमस्कारः। मम नाम अखिला। अहं बेङ्गलूरुनगरे वसामि। अहं हर्षसेवाकेन्द्रद्वारा पठन्ती अस्मि।
अहं बाल्ये किञ्चित् पठितवती, किन्तु इदानीमेव क्रमेण पठन्ती अस्मि। तदेव। धन्यवादाः। महोदय कृपया अभ्यासवर्गस्य उपरि किञ्चित् वदतु। ते आगन्तुम् इच्छा किञ्चित् उद्घच्छति चेत् बहु सम्यक्। तदेव कक्षायां किं शिक्षकाः पाठयन्ति तद्विषये किञ्चित् पुनरवलोकनं कुर्मः। तदनन्तरं सर्वे उक्तवन्तः गृहकार्यम् अस्ति इति। गृहकार्यसमापनानन्तरं गृहकार्यविषये क्लेशाः सन्ति चेत्, अतः पूर्वमेव क्लेशाः सन्ति चेत् चर्चां कुर्मः। तदनन्तरम् इतोपि समयः अस्ति चेत् इतोपि अधिकम् अभ्यासं कर्तुं शक्नुमः। किञ्चित् सम्भाषणार्थम् अपि प्रयत्नं करणीयम् इति चिन्ता अस्ति, किन्तु पश्यामः कीदृशं चलति। धन्यवादः। धन्यवादः महोदय। भवन्तः श्रुतवन्तः बहु सम्यक् रीत्या सम्भाषणं करोति। तु तत् गत्वा केवलं श्रुत्वा एव सम्भाषणस्य कृते बहु सम्यक् भवति। तु कृपया गच्छन्तु सर्वे अभ्यासवर्गे, बहु सम्यक् भवति। भवन्तः संस्कृत ज्ञानवर्धनार्थम्। अनुराधा अनंत महोदय, भवती अहम् इदानीमेव दृष्टवती। भवती अपि किमपि वदति वा? भवत्याः परिचयः? भवती मालती कक्षा कक्षायाः शिक्षिका अस्ति खलु? वदतु कृपया। सहशिक्षिका नास्ति, कमलं वर्गस्य सहशिक्षिका नास्ति, कोआर्डिनेटर्, मैनेजर् तादृशम्। अहं सूर्या महोदया उक्तवती किल, तस्याः सहपाठी अस्मि, आसम् गतवर्षे। मालती कक्षायां पठितवती। अधुना अहं चिन्तयामि कानिचन कान्सेप्ट्स् मम ज्ञानं स्वल्पमेव। चित्तनप्रयोग, कर्मणि, तानि विषयानि मम ज्ञानं वर्धनीयं। तदेव अहं अत्र योजितवती। मम अपि तदेव स्थितिः अस्ति। तु भवती मया सह किञ्चित् भवती अपि अधिकं कर्तुं शक्नोति। न तदेव नास्ति। आम् निश्चयेन। विनयता भवती उक्तवती तादृशं नास्ति। मम स्वज्ञानं कानिचन कान्सेप्ट्स् मध्ये स्वल्पमेव, लघु एव। दृढमेव आवश्यकं खलु? भवती तु जानाति कान्सेप्ट्स्। तो इदानीं सर्वे मिलित्वा कुर्मः। तदेव मम आशा अपि अस्ति। अत्र यदा अहं पूर्वं भवती विनम्रता दर्शयति, तावदेव। सम्यक् जानाति, अहं वदामि, भवती सम्यक् जानाति, विनम्रता दर्शयति, तावदेव। आम्, विनम्रता दर्शयति। बहु सम्यक् पाठितवती। एन्तूसियासम् अस्ति भवत्याः समीपे। भवतीं दृष्ट्वा अहमपि एन्तूसियासम् ऐ गाट् इट्। अनन्त आम्। धन्यवादः। उत्साहं तु अस्ति एव। ज्ञानं कियत् अस्ति इति न जानामि, परन्तु चिन्ता नास्ति। आम्। चेन्नै नगरे छात्र अनु महोदय भवती कृते एव उक्तवती। एवं वा? भवती सम्यक् जानाति, अहं सह छात्र आसम्, अहं जानामि। दिस् इस् म्यूचुवल्। अहं भवती वदामि, भवती अहं वदामि, तादृशं न महोदय। धन्यवादः। बहु सम्यक्। तु इदानीम् अहं स्क्रीन् शेर् कृत्वा एतस्यां कक्षायां किं कुर्मः इति एकवारम् अहं दर्शयामि। एकनिमिषम्। सर्वे द्रष्टुं शक्नुवन्ति वा? शक्नुवन्ति खलु? अत्र इदानीं सोपानानि सन्ति। भवन्तः सर्वे जानन्ति एव, यदा आरम्भं कुर्मः तु केवलं यदा मातृभाषा आरम्भं कुर्मः तु तत् सोपानानि कानि इति वयं जानीमः एव। प्रथमं तु गृहे श्रुत्वा उक्त्वा एव
वयं सर्वे ज्ञातुं शक्नुमः, अस्माकं ज्ञानं वर्धति। अत्र तु संस्कृतेन सह तादृशं न भवति, यतः गृहे न श्रोतुं शक्नुमः। तु अस्माकं कृते ज्ञानवर्धनार्थं कथं करणीयम् इत्युक्ते अखिलमहोदयायाः अभ्यासवर्गे गत्वा तस्याः सम्भाषणं शृण्वन्तु। अनन्तरं भानुमहोदयस्य कक्षायामपि गन्तुं शक्नुवन्ति, सूर्यमहोदयस्य कक्षायामपि गन्तुं शक्नुवन्ति। श्रुत्वा श्रुत्वा ज्ञानवर्धनं भवेत्, तदेव अस्ति। अनन्तरं यूट्यूब् मध्ये अपि बहवः जनाः, महापुरुषाः सन्ति, ते संस्कृतेन उक्तवन्तः, तदपि द्रष्टुं शक्नुमः। मम अपि आवश्यकम्, अहमपि श्रोतुम् इच्छामि। समयः, जयकुमार महोदयः उक्तवान्, समयस्य क्लेशः एव अस्ति। तो यदि भवन्तः सर्वे किमपि पश्यन्ति, किमपि यूट्यूब् मध्ये किमपि एकः पुरुषः अस्ति, सः सम्यक् वदति, एकं 5 निमिषस्य कृते किमपि चलचित्रम् अस्ति चेत् तादृशं कृपया ग्रुप् मध्ये प्रेषयन्तु, सर्वे द्रष्टुं शक्नुमः। तु प्रथमं तु श्रुत्वा उक्त्वा तादृशमेव। अनन्तरं भवन्तः सर्वे विजयमहोदयः अस्ति, प्रीतिमहोदयः अस्ति, सर्वे तु सस्यं पठितवन्तः इति भवन्तः उक्तवन्तः। अनन्तरं प्रिया महोदय, भवती संस्कृतभारत्याः समीपे गत्वा कृतवती। सस्यं परिचयः इदानीं प्रवेशस्य परीक्षाम् इदानीं समापितवन्तः सर्वे। तत्र समापनं कदापि न भवति। किमर्थम् इत्युक्ते परीक्षायाः कृते वयं न पठामः, वयं ज्ञानवर्धनार्थं पठामः केवलं। प्रवेशपाठ्यक्रमे विभक्तीनां परिचयम् अभवत्। तत्र अहमपि कृतवती, भवन्तः सर्वे अपि कृतवन्तः। अकारान्तपुंलिङ्गः, ऋकारान्तपुंलिङ्गः, पुल्लिङ्गः, अनन्तरं सकारान्तपुल्लिङ्गः, सर्वे कृतवन्तः। परन्तु सुलभरीत्या मुखतः वाक्यानां मध्ये तान् शब्दान् उपयुज्य वक्तुं न शक्नुमः। अहमपि न वक्तुं शक्नोमि। शिरस् शब्दः अस्ति, नपुंसकलिङ्गशब्दः, सकारान्त शिरस् शब्दः अस्ति। चिन्तयित्वा एव अहं वक्तुं शक्नोमि, सुलभरीत्या मुखतः न आगच्छति। तु तत् करणीयं चेत्, तादृशं यदि सुलभतया वदनम् आवश्यकं चेत् तु प्रवेश इति पाठ्यक्रमाः कदापि समाप्तम् इति न वक्तुं शक्नुमः। पुनः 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 पठनीयं। तु गृहकार्यं मध्ये, प्रथमगृहकार्यं मध्ये अकारान्तपुल्लिङ्गः, आकारान्तस्त्रीलिङ्गः, अकारान्तनपुंसकलिङ्गः, 3 शब्दान् दत्वा तत्र कृपया कण्ठस्थीकुर्वन्तु इति लिखितमस्ति। यदि तान् शब्दान्, ते शब्दाः तु बहु सुलभं सन्ति। तु यदि भवन्तः जानन्ति तु अग्रे गच्छन्तु। उकारान्तपुल्लिङ्गः, ईकारान्त स्त्रीलिङ्गः, तादृशं गच्छन्तु, कण्ठस्थीकुर्वन्तु। एकं शब्दं नीत्वा कण्ठस्थीकुर्वन्तु। एकं दिनं, नो चेत् एकवारस्य कृते कुर्वन्तु। गृहकार्यं तु भवति एव। तत्र प्रथमवासरे वयं ध्वनिमुद्रणं कृत्वा प्रेषणीयम् इति न लिखितवन्तः। आगामी गृहपाठस्य आरभ्य ध्वनिमुद्रणमपि प्रेषणीयं। परन्तु केवलं पठित्वा रामः रामौ रामाः तादृशं मास्तु। मनसि स्थापयित्वा विना, पठनं विना, केवलं मुखतः ध्वनिमुद्रणं कृत्वा प्रेषयन्तु। तत्तु बहु लाभदायकं भवति। अनन्तरं तान् शब्दान् उपयुज्य वाक्यानि अपि रचयितुं प्रयत्नं कुर्मः। कक्षायां, नो चेत् गृहकार्यं मध्ये चिन्ता नास्ति। तु इदानीम् अस्माकं स्तरः तु परिचयः इति स्तरः अस्ति। लता कक्षा इति अस्माकं कक्षायाः नाम। तु अत्र तु किं कुर्मः इति अहम् अग्रे वदामि।
अग्रे गत्वा मालती इति कक्षा भवति, तत्र अनुराधानन्द महोदय, सूर्या महोदय सर्वे कृतवन्तः। अनन्तरं कमलम् इति अस्ति, तत्रापि केचन जनाः योजितवन्तः इति अहं चिन्तयामि। तो अग्रे गत्वा गत्वा बहवः विषयाः सन्ति, पठितुं शक्नुमः। तत् यदि परन्तु केवलं परिचयायाः कृते एव अहं पाठयामि अत्र इति नास्ति। परिचया इति परीक्षा अस्ति, तस्य पाठ्यक्रमाः सन्ति। there is an outline, there is a syllabus. परन्तु यदि वयं सर्वे अत्र आगत्य अहम् एकं श्लोकं पठितवती अद्य, तत्र विसर्गसन्धि एतादृशम् अस्ति, कथम् अस्ति इति कोऽपि पृच्छति चेत् बहु सम्यक् वयं सर्वे मिलित्वा पठितुं शक्नुमः। नो चेत् कोऽपि आगत्य पृच्छति, तत्र तृतीया विभक्त्यां रामेण इति अस्ति, परन्तु देवशब्दे कथं भवति, देवेन इति अस्ति, नकारः नकारः, किमर्थं तादृशं भिन्नम् इति कोऽपि पृच्छति चेत् तदपि पठितुं शक्नुमः। अस्माकं इच्छानुसारं वयं पठितुं शक्नुमः। तदेव मम इच्छा, अहमपि पठितुम् इच्छामि, पाठयितुमपि इच्छामि। तु कोऽपि अस्ति चेत् किमपि जानाति चेत् कृपया वदतु, तदेव अस्माकं लक्ष्यं भवति कक्षायां। परन्तु परिचय इति परीक्षायाः कृते निश्चयेन पठामः। भवन्तः सर्वे परीक्षायां गत्वा सम्यक् रीत्या लिखन्ति अपि, तो तदेव सम्यक्, यतः we need to have a system by which we know that we are improving. So if we have exams, we will keep improving. तदेव अस्ति, परन्तु we have to stick to that only, तादृशं मम चिन्तनं नास्ति। तदेव। तो अद्य अत्र लता कक्षायां किं किं पठामः, पाठ्यक्रमाः काः इति इदानीं पश्यामः। प्रवेशा मध्ये यदा भवन्तः सर्वे पठितवन्तः, तत्र लकाराः आसन्, तत्र गच्छति, अगच्छत्, लट् लकारः वर्तमानकाले, भूतकाल लकारः, लङ् लकारः, लोट् लकारः, तादृशं पठितवन्तः। अनन्तरं भवन्तः सर्वे त्वान्तं, ल्यबन्तं, तुमुनान्तं सर्वे पठितवन्तः। परन्तु तत्र सर्वत्र सर्वाणां वाक्यानां प्राधान्यं तु कर्ता। You learnt only कर्तरि प्रयोगः, active voice. Parantu, if you go and see in YouTube videos, some of the great Sanskrit scholars, if you go and listen to them, यदा अहं संस्कृत भारत्याः प्रशिक्षणं मध्ये अहं गतवती, तत्समयम् अहं केचन जनाः आगताः, ते तु बहु सुलभतया they used a passive voice, but I could not understand. It was very difficult for me to understand. In this atra lata kakshayam atra parichayam bhavati karmani prayogasya. So we will take the same lakaras, all the lakaras that we used with where the karta was pradhanyam. We are now going to see how to make the karma pradhanyam. We are going to use karmani prayogaha. And if there is no karma padam, how to just indicate an action. Bhave prayogaha. We are going to learn bhave prayogaha. For all the 4 lakaras, we are going to see how to do it using pratyayas also. So tatra pratyayaha santi ta pratyayah iti aniyar tavyat pratyaya staha te api karmani prayoge upayogam kartum shaknumaha. Upayogam eva tatra eva upayogam bhavati. Katham upayogam karaniyam iti atra pashyamaha. So the difference, one of the big differences in pravesha we did kartari. Here we are going to do karmani and bhave. Karmani and bhave are pretty much the same. Bhave is just, there is no, we are going to, it's mainly bhavam suchayati. Tadeva. Parantu the formulas are the same. So we are going to do that. Tadanatram, there is one lakara which we have not learnt, one kartari lakara which we have not learnt in pravesha. Tatu ling lakara asti. We learnt lot lakara. Lot lakara kutra upayogam kartum shaknumaha. Yadi amantranam no chet nimantranam. So if it is an order or a request tadrisham. Ling lakaraha api, you can use it amantranam, nimantranam madhye api upayogam kartum shaknumaha. It is also used for probability. So we'll learn ling lakaraha also, and then we'll learn that also for karmani prayogaha. Now,
everywhere in Sanskrit, when we are using these, one of the first things you would have learned in Sanskrit when you were learning even Pravesha, one of the beauties of the Sanskrit language is that we can rearrange the words don't have to be in a specific order. We can rearrange them, but the meaning still holds good. It doesn't matter what order we put the words in. And the reason for that we found was because the vibhakti is held within the word itself. Khalu. So the sarvanam padanam vibhakti yukta eva padam bhavati. Khalu. Vibhakti yukta padam ityukte kim? Tat padam eva, tat shabdha eva vadati. Adhikaranasya krite va, locative case va, karma padam asti va, karta asti va. That word, if you take it by itself, that word itself will tell you what it is. Khalu. But when we want to give more description about the words, when we want to add adjectives about the words, when we want to describe either the karta, we want to describe the karma, we want to describe the action, whatever it is. For all of them, we have to have descriptive words. So now we're going to make harder sentences. So for that, when we have Ramah gacchati, so Ramah asti. Parantu, saha ekah tatra ekah Ramah asti, anyatra tatra ekah Ramah asti. Yadi asti, tadrisham asti chet, chintayatu. To aham vadami, saha Ramah gacchati. So the sarmanama, there, that Rama gacchati. Eshah Ramah gacchati. So you're using the pronouns to give sort of an adjective. You're saying that Rama goes, this Rama goes. So that is Visheshya Visheshana Bhavaha. So Visheshyam asti, Visheshyam kaha, tatra Ramah asti. That is, he is the main, Mukhyam asti. Visheshanam, so sucheti, kim, what are the qualities of Rama? Saha Ramaha, Saha Sundaraha Ramaha, Saha Chaturaha Ramaha. So we are going to learn Katham. How are we going to use these Visheshanam to describe Rama, to describe Sita, to describe Vanaraha, whatever it is. So we're going to use Visheshya Visheshana Bhavaha. That is another Patyakramaha Lata Kakshayam. Chittachana Prayogaha, Sankhya Vachaka Shabdaha, Purna Pratyayantaha. These words seem a little complicated, but all it is saying is they are all going to be used in adjective format. So once we understand the adjective format, Chittachana Prayogaha Madhye Kim Bhavati? Tatra ekah purushah asti. Parantu aham na janami kaha asti iti. Kaschana purushah asti. Chana iti. Chana will tell you some man. Chana, chit chana will tell you like that. It gives you an idea that there is a person, but you don't know who that person is. So that's what the chit chana, that is just a pratyaya that you add at the end of the kaha kauke tadrisham. If you have the prashnavachaka shabdaha, we'll add the chit chana and we'll see how to form sentences. Now the formulas are easy. It is the usage that we have to dridham bhutavyam. So we have to get used to those. We'll do abhyasam in that. Sankhya api ekah purushah asti, dvau purushau staha tadrisham asti khalu. That is also an adjective. Prathamaha purushah asti, tatra there is a line. Prathamaha purushah asti, dvitiyaha purushah asti. That is also an adjective. That is the beauty of Sanskritam. In English and all that, the first, the second, all that is not exactly an adjective format. It can be you can use Sankhya Shabdaha, you can use it in any way. It is not necessarily an adjective. But in Sanskrit, it is necessarily used usually as a Visheshya Visheshana Bhavaha, or sometimes we leave the Vishesham and you only use the Visheshana. We'll get to it later. So tatra asti. Anantaram kechana janaha atra uktavantaha shlokaha shlokan patitum icchanti tadrisham. Tatra sandhihi iti karyam bhavati. So in shlokas, what is the problem? All the words are usually, they put them together and create these complicated words. So our job is to break those words up into simple words. See how they had been put together and break them up so that we can understand it. So sandhi karyam yadi vayam avagantum shaknumaha tu tatra bahu labhadayakam bhavati. Shlokan madhye vichedam kritva, pada vichedam kritva artham nyatum shaknumaha. Tadeva asti. So there are swara sandhis. So yada swaraha yojayati swara sandhi bhavati. No chet visarga sandhi. Visarga sandhi bahu labhadayakam asti. Parichaya pathyakrame nasti. Parantu shlokan pathamah chet visarga sandhi tu nischayena bhavati.
तो तत् अवगन्तुं शक्नुमः चेत् अस्माकं कृते बहु सम्यक् भवति। तदेव। अनन्तरम् अन्ये विषयाः अपि सन्ति। अन्व्यक्रमः, अहम् इदानीमेव उक्तवती, संस्कृतं तु कथमस्ति, we don't have to have एकः क्रमः न आवश्यकं। एकं वाक्यं मध्ये क्रमः न आवश्यकं। प्रथम एकं पदं भवति, अनन्तरम् एकं पदं भवति, we can मिश्रणं कृत्वा अपि वक्तुं शक्नुमः। यदि श्लोकानां मध्ये वयं पश्यामः, तत्र they have to use these meter rules. छन्दस् उपयुज्य एव ते लिखन्ति. So what they do is to make it follow the meter. They actually move the words around to make it follow the meter. It's not necessary that it has to be in the same way that we say it, that makes sense when we speak it, right? Parantu yadi avagamanam avashyakam chet, we should put it in the order that makes sense to us. That is all that is Anvyakramaha. And that is one of the most useful things I think that we will learn in Lata. So that we are able to understand shlokas, we are able to understand things when people speak, how to even understand what is the root of the sentence, and then go and build from there and understand the meanings. Tadeva Anvyakramaha. Kavya katha tu asti eva. Atra tu Raghuvamshasya katha asti. Bahu samyak asti अस्माकं कृते, तो तदपि पठामः। सुभाषितानि सन्ति एव। सुभाषितानि मध्ये अपि परिचय पुस्तके कथं कृतवन्तः, अन्वयक्रमः कृत्वा एव कृतवन्तः। तदपि बहु सम्यक् लाभदायकं भवति। अनुवादपद्धतिः, कथम् अनुवादं करणीयं, क्रमः अस्ति, तदेव अनुवादपद्धतिः। सूक्तयः इत्युक्ते सम्यक् ये उक्तवन्तः तदेव सूक्तयः इति। तत्र सूक्तानां मध्ये किञ्चित् व्याकरणं किञ्चित् अधिकं भवति। So we might not understand the full grammatical import of all the words, but we will do our best. Whatever level we reach, we will do. But we will understand general import of the statement, suktinam madhye. Anantaram vyavaharika shabdavali. Tatru प्रतिदिन दैनन्दिक व्यावहारं मध्ये केचन शब्दाः सन्ति, ते बहु उपयोगं भवति, तु तदेव व्यावहारिक शब्दावली। अनन्तरं चाटुश्लोकाः, प्रहेलिका इव समस्याः मध्ये, when I was studying it, I had to look at the answers and then go back and read the original samasya. We will try to see if we can figure it out for ourselves, but it's useful either way. अनन्तरं संग्राह्य विषयाः, पदसङ्ग्रहः इत्युक्ते एकः धातुः अस्ति चेत् तत्र तस्य रूपाणि दत्तवन्तः, तत्र वयं पठित्वा किञ्चित् सुलभतया वक्तुं शक्नुमः, तदेव अस्ति। There is classes once a week. These are just the general notes. The classes once a week. There are 3 batches. Please, you can go to any of the batches. I don't think, I hope if Bhanu Mahodaya, Surya Mahodaya, I don't think any of us have any issues with anyone going anywhere. We just want you to learn. So please feel free to move. You can attend more than one. You can attend whichever one is comfortable. Please attend one though and ask questions in the class. Tattu avashyakam. Anantaram class notes, books, tutorials. Bhanu Mahodaya, Bhavan, can you show them the class notes and the books and the tutorials and give a little bit of explanation if you don't mind? Astu, karomi. I'll stop the share 1 minute. Ekavaram, please go back to the slides and go to the previous one. Kshamyatam. अत्र विसर्गसन्धेः किञ्चित् परिचयं दातव्यं, किमित्युक्ते परिचयस्य परीक्षार्थम् अपि विसर्गसन्धेः किञ्चित् एव अस्ति, अतः पाठनीयम् अस्माभिः। तावदेव। निश्चयेन, धन्यवादः। क्षम्यतां, विकल्पः नास्ति। विकल्पः नास्ति, पाठनीयमेव। It's not optional. It's not optional. Tattu paఠनीयम्। परिचयरूपेण एव। आम्, धन्यवादः महोदय। भवान्, अहम् इदानीं स्टाप् शेर् करोमि वा? भवान्? अस्तु। धन्यवादः महोदय।
मम सङ्गणकं दृश्यते वा? मम सङ्गणकं दृश्यते वा? आं महोदय। अस्तु. So Lata students, sorry, Sasyam students, Arsha Seva Kendram students would already know a little bit about the class notes. So in every class we have this class notes which contains all the information one would require as a student. So atra कक्षायाः अनन्तरं वर्गाणां कृते Zoom लिङ्क् किं भवति इति दातव्यम् अस्ति। समयः कदा अस्ति तदपि दृश्यते अत्र. So all the classes, all 3 classes and all 2 Abhyasa Vargas or tutorials, they use the same Zoom link. These are the timings for the 3 classes. And these are the timings for the 2 Abhyasa Vargas. The Tuesday one is run by Akila Mahodaya. The Thursday one is run by Preeti Mahodaya. Anantaram, we have a signal group where we can have discussions. All the teachers and all the Upasikshakas, the tutors, they're all on signal and we are all ready to help you. So ask any questions that you may have. अनन्तरं क्लास्रूम् मध्ये गृहकार्याणि सन्ति. सो एकवारं I know Vijay Mahodaya knows about this and प्रायः Priya Mahodaya also knows about classroom. Yes, Mahodaya. Rajashri Mahodaya, भवती जानाति वा classroom किम् इति? Little bit, yes. अस्तु, एकवारं वदामि. Classroom is basically the place where we upload, where we post the homework and upload and the students will upload their homework. Right now there is nothing here, but once we assign a homework, this is the place you will go to see what the homework is, and you'll see all the homeworks from the past, and you'll also, for everybody, you'll see your own performance over a period of time, how many marks you secured in each homework. And the main thing here, especially for the new students, is the problem or the challenge they run into is, how do I submit my homework? I'm new to classroom. I've never scanned a homework that I've written on a piece of paper. How do I do that? So we have run into this question multiple times. So that is why we created 2 documents. One is just a plain text document that shows you step by step on how to upload your homework to Classroom. The same thing, because it is 2022, we have also put together small 1-minute videos or 2-minute videos. As Jaykumar Mahodaya said, 5-minute videos nobody will watch. So these are all simple 1 minute, 30 seconds type of videos. They show you step by step on how to upload your homework. It shows you what app to download, how to install it, and once you have finished your homework, how to take a picture of your homework and upload it to Classroom. Very straightforward, but if you still run into issues, ask us. One of us will be happy to help you. These videos? Punah vadatu. These videos are in the drive, is it? So all the links that I'm talking about, all the documents, videos, etc., they are the links to those are in the class notes. So use the class notes as your primary source for all information. So look here first. So in this document only, the link to the videos is there. The link to the Word document is there on how to submit homework. The link to the Classroom is there. And if you are not yet on Signal, you can click on this and join the Signal group. If you forget what is the link, Zoom link for the classes or the tutorials, everything is here. So go here first
whenever you have a question. If you still have a question, ask us. Okay, thank you. अस्तु अनन्तरं अत्र अस्माकं पञ्जीकरणविवरणानि अपि सन्ति, registration details, and if you want to change a class, you can do this formally. But as Anuradha Mahodaya said, and as Surya Mahodaya said in her class yesterday, the three of us don't care which class you go to. You attend all three classes if you have the time, or any two or any one. Our main goal is for everybody to learn. You learn from us and you teach us. So these are the textbooks that we will be using in the class. So the reason we have so many books is two reasons. One, we are going to assign homeworks from each of these books, and depending on which homework we find is more relevant to our class, we'll pick from one of the books. The other aspect is we want everybody to be able to read Sanskritam very fluently. So speaking is one aspect, but reading is also another aspect. Especially as Anuradha Mahodaya pointed out, when the words become longer and longer, either because of sandhi or samasa, it becomes hard to read. So we need to have some patana abhyasa, reading also. So we will select certain stories or certain pages from each of these books and read them in the class as time permits. If you have difficulty in securing these books, let us know. We will try to help you depending on where you live. And then after every class, we add whatever was taught in that class in the class notes. So for each week, we will list out all the things that we taught. For example, Anuradha Mahodaya already covered all of these things, and Surya Mahodaya was able to read, have the class read a katha in her class. I was not able to. I'm a little slow. Parantu, whatever is taught in the class is listed here. And then as soon as the class is done, we will upload the videos to YouTube and provide a link to each video. And if you use any slides, we will provide a link to the slide deck also. And then every week we will have a homework. It will show you the homework number and more importantly, the date on which it is due. And then it will tell you if we have 10 questions in the homework, we may want you to memorize 3 of them and submit only 5 of the questions. So it will list what are the things you need to submit as part of your homework. The one thing that we request all of you to do is to handwrite the homeworks and not type it in, because as you write, it will enter your mind more easily and stay there. Tavadeva Mahodaya. आम् धन्यवादः महोदय। अहम् इदानीं केवलं दशनिमिषः एव सन्ति इति चिन्तयामि, परन्तु एका लघुकथा अस्ति, आङ्ग्लभाषायाम् अस्ति, बालकेभ्यः एव अस्ति, परन्तु यदि वयं सर्वे मिलित्वा अनुवादं कर्तुं शक्नुमः वा इति तदेव मम प्रश्नः। अहं द्रष्टुम् इच्छामि सर्वे कथं. There is no problem. Please try your best. We'll try to add one at a time. So, Vijaya Mahodaya, can I say something? Please. Anytime. Yeah. I mean, whatever you have discussed about this detailed syllabus. Yes. Can this be put in the classroom list that what all listed there? Is it possible? Yes, we can share that one slide, Mahodaya. Yeah. So Vijay Sundara Mahodaya, just like we did for Sasyam, we will share the slide deck and the link to that will be in the class notes. Okay. Right. So for Sasyam students, there won't be any change in the way the classes are run or how the information is presented. It's the same. Sure.
धन्यवादः. Do you have any questions, Vijay Mahodaya, about any of the things that I just talked? I didn't even stop for questions. Kamyatam, does anyone have any questions about? You want me to open the slide deck for this one? Does anyone have any questions about this one? No, I think as we progress, session by session, I think we will come to know what is the Chit San Prayog and what is Sankhya. Absolutely. Yes, everything is one of the. It will take probably this will take a long time to finish, right? This is a 1-year syllabus. So we will definitely cover each of the things in details. We'll have abhyasas for every one of them. And as and when you feel the need, please let us know. If you need, a little bit more in-depth coverage of anything, please let us know. Yeah. But one good thing I have now learned, understood is that, compared to previous session, this session, in addition to attending the one session that I am registered, there are 4 other options, like, other 2 sessions and, tutorials are there. So that will be really helpful. If anyone has missed out, we can watch and do that. And during the last 6 to 8 weeks of my examination time, I have heavily relied on these videos and tutorials in addition to the Pravesha book. So it's very good. Now there are 4 other options for really to go through that once again. Thank you. I really recommend, if you have the time, to please attend more than one. I know time is a problem, but the more we listen, my Sambhashanam is also not that great, but only whatever I've reached so far is mainly through listening, because he can read, he can do abhyasam, right? But the speaking doesn't come unless we hear. Sure. So Bhanu Mahodaya bahu samyak ritya vadati, Sanskritena vadati, Surya Mahodaya api, Akila Mahodaya api, sarve bahu samyak ritya vadanti. To shrutva अस्माकं कृते तु बहु सम्यक् लाभदायकं भवति. Bhanu Mahodaya has really, constructed the foundation in the first session. So it should be very helpful. Nishchayena. And any feedback as the course goes on, please, we are a very small class. This is fantastic. Please provide feedback as and when necessary. You can, in the middle of something, if you want to raise your hand in the Zoom. Or at the end of something, when I stop and I pause, I have a problem. I should tell you all. When I'm very excited about something, I tend to run on. So if I'm running on and you're not understanding something or you have a question, please feel free to stop me. There is no harm in that at all. But everybody should not talk at the same time, because then the video recording is a little bit problematic. But this is an interactive class. Ahamapi chhatra asmi, Sanskrit chhatra asmi, sarvada chhatra bhavami eva. So I have a lot to learn from all of you also, in terms of what you know, in terms of the shlokas and the Vedas and Preeti Mahodaya's Kavyani, sarve. It will be very nice to learn from all of you. So tadeva asti. Shall we just quickly try this Anuvadam? Is everybody okay with spending 10 minutes on this? It's a very simple. Mahodaya, can I just quickly take 30 seconds? Kshamyatam. Yeah, stop share karamudha. No. So whatever I talked about the class notes was, I just realized it was more geared towards the Sasyam students. But Rajashri Mahodaya is new to Arsha Seva Kendram. Mahodaya, Prashna Santi va about the class notes or anything that I talked about? Astu. Dhanyavada. Mahodaya, we can't hear you because actually Vijay Mahodaya has to mute, I think. Oh, There's okay. some disturbance. Okay. Vijay Mahodaya, there's some noise in the background. I'm not entirely sure what it is, but maybe fan, Mahodaya. Is it the fan? Oh, that's not a problem. I think that so, you can't help. Tattu avasyakameva no chet upaveshtum na shaknumaha. Chinta nasti. Shall we try going? I'll call on people. Shall we try just doing quick translation Sanskritena? Pratham Anuradha Mahodaya bhavati prathama paragraph bhavati karoti va? Mahodaya, there is a rose apple on a riverbank. Rose apple tree on a riverbank. Jambuphalam. Jambuphalam. Nadyaha tire ekah jambuphala vrikshah asti.
बहु सम्यक् आम् In the tree a monkey resides. तस्मिन् वृक्षे एकः वानरः वसति. Daily he eats sweet rose apple fruits. प्रतिदिनं सः मधुराणि जम्बूफलानि खादति. सः खादति बहु सम्यक् सः मधुराणि जम्बूफलानि खादति. So for those of us who have not done the विशेषण भावः, this is an introduction there. Sweet rose apple fruits. Madhurani because the rose apple fruits are itself in bahuvachanam. Okay, that doesn't matter, not a problem. Agre gachamah. Agre Preeti Mahoday bhavati agrimam karoti va? तस्याः नद्यां not तस्याः sorry तस्यां नद्यां सम्यक् एकः मकरः वसति. He is the monkey's friend. सः वानरस्य मित्रः अस्ति. मित्रः वा? Sorry, मित्रः न, मित्रम् अस्ति. मित्रः मित्रं द्वयोः मध्ये किं भिन्नः? मित्रः इत्युक्ते सूर्यः, मित्रः इत्युक्ते धन्यवादः. अग्रे क्षम्यतां मास्तु, नावश्यकं. That monkey gives the sweet fruits to the crocodile also. सः वानरः मकराय सम्यक् मधुराणि फलानि यच्छति. सम्यक् बहु सम्यक् उत्तमम्. अग्रे राजश्री महोदय भवती पठति वा? Once the crocodile gives the fruits to his wife. Ekada makaraha phalani, jambu phalani tasya bharyaha dadati. सम्यक्. इदानीं कस्मै ददाति नो चेत् क्षम्यतां कस्याः न तस्य. what is fourth चतुर्थी विभक्ति for कः शब्दः? कस्यै. धन्यवादः. Sorry, I'm a little nervous, so I tend to forget words when I'm nervous. But कस्यै ददाति? कस्यै ददाति वदतु. तस्य भार्याः कृते तादृशं वक्तुं शक्नुमः. नो चेत् भार्या शब्दः सीता शब्दः अस्ति खलु. सीता शब्दस्य चतुर्थी विभक्ति का? सीतायै तु भार्यायै ददाति. सम्पूर्णवाक्यं वदतु कृपया पुनः. एकदा मकरः तस्य भार्यायै मधुराणि फलानि ददाति. सम्यक्. अग्रे. Crocodile's wife eats the fruits. मकरस्य भार्या फलानि खादति. बहु सम्यक्. अग्रिममपि पठति वा? आमाम्. He thinks he who eats sweet rose apple fruits every day, what kind of heart will his be? I've written it so that it's direct translation from Sanskrit to English so that it's easier. करोतु. सः चिन्तयति. सः वा सा वा? सा चिन्तयति. He who eats sweet rose apple fruits. यः मधुराणि जम्बूफलानि प्रतिदिनं खादति तस्य हृदयं कः कीदृशः तस्य हृदयं कीदृशः तस्य हृदयं कीदृशं भवति इति चिन्तयति. बहु सम्यक्. यः प्रतिदिनं मधुराणि जम्बूफलानि प्रतिदिनं खादति तस्य हृदयं कथं भवति, तस्य हृदयं कीदृशं भवति इति सा चिन्तयति. बहु सम्यक्. भवेत् इति वदनीयं वा? भवेत्. इफ् यू वाण्ट् टु यूस् प्रोबबिलिटी. इदानीं विधिलिङ्ग् न पठितवन्तः खलु सर्वे? तो भवति. कथं भवति अपि
भविष्यति अपि कथं भवति कथं भविष्यति द्वयमपि तत्र चिन्ता नास्ति खलु महोदय सूर्यमहोदय द्वयमपि सम्यक् महोदय धन्यवादः धन्यवादः अग्रे अग्रे इदानीं राजश्री महोदय उक्तवती खलु विजया महोदय भवान् वदति वा महोदय विजय महोदय अस्ति वा नास्ति वा आं चिन्ता नास्ति पुनः अनुराधा महोदय भवती करोति वा प्रिया महोदय अपि अस्ति महोदय क्षम्यतां प्रिया महोदय भवती वदतु क्षम्यतां चिन्ता मास्तु महोदय So she says to the crocodile, I desire that monkey's heart. Bring it to me. You must give it to me. Ataha sa makarasya says to the crocodile. Aham priya mahodayam vadami. Makarayam. Makaram ukta. Vadami. Vadati. Vadati. I desire. Okay. Aham vanarasya hridayam ichchati. Ichchami. Aham vanarasya hridayam ichchami. Anayatu. Mama samipe anayatu. Tvam. भवान् उपयुज्य मध्यमपुरुषे किञ्चित् क्लेशः अस्ति चेत् चिन्ता नास्ति भवान् उपयुज्य भवान् आनेतुं ददातु अपि सम्यक् बहु सम्यक् एकम् अन्यमपि करोति वा भवती महोदय can you repeat that sentence once वदतु अतः सा मकरं वदति अहं वानरस्य हृदयम् इच्छामि मम समीपे आनयतु सम्यक् भवान् ओके मह्यं ददातु सम्यक् भवान् मह्यं ददातु उत्तमम् अवगतवती वा महोदय अग्रे अनुराधा महोदय भवती पुनः करोति वा महोदय after hearing that the crocodile comes to the bank of the river tat shrutva makarah नद्याः तीरे प्रत्यागच्छति आगच्छति इत्युक्ते तत्र कुत्र आगच्छति ओके सो इट इज you have to use द्वितीया भगिनी सम्यक् आम् ओके सॉरी मकरः नद्याः तीरम् आगच्छति सम्यक् उत्तमम् वानरेण सह नद्याः जले तरति सम्यक् उत्तमम् आम् प्रीति महोदय भवती अग्रिमं करोति वा On the way he says, oh monkey, my wife desires your heart. Apologies, she's pregnant. I will fulfill her wish only. मार्गे सः वदति हे वानर भवतः भार्या no not my wife मम भार्या भवतः हृदयम् इच्छति क्षम्यतां सा प्रसूति अस्ति प्रसूति गर्भिणी सा गर्भिणी अस्ति अहं तस्याः I will fulfill her wish only अहं तस्याः इच्छां
पूरयामि. सम्यक्. एवं only, what is the only over there? एव पूरयामि. अहं तस्याः इच्छां पूरयामि एव इति. ओ पूरयामि एव. पूरयामि एव, अन्यमार्गः नास्ति मम समीपे इति सः वदति. तदेव. अस्तु, धन्यवादः. उत्तमम्. अग्रे प्रिया महोदय भवती करोति? प्रिया महोदय वा? प्रिया महोदय भवती करोति वा? Mahodaya. After understanding the crocodile's speech, the clever monkey says quickly, "You're a good husband, but I have placed my heart in that tree. Take me there quickly to fulfill her wish." After understanding the crocodile's speech, Makarasya vajanam ज्ञात्वा चतुरः वानरः says quickly is शीघ्रं वदति. त्वं उत्तमं पतिः, तत्र पतिः अस्ति खलु, सो उत्तमः पतिः लिङ्गः अस्ति खलु, उत्तमः पतिः. इवन इफ यू लीव द पतिः आउट, यू कैन से त्वम् उत्तमः इति वक्तुं शक्नुमः खलु, यू आर गुड इति. बट बिकॉज इट इज टुवर्ड्स अ मेल, यू से त्वम् उत्तमः पतिः. त्वम् उत्तमः पतिः. बट परन्तु अहं मम हृदयं वृक्षे स्थापयति. तस्मिन् वृक्षे स्थापयति. But how do you say I have placed? It is past tense. स्थापितवान् अस्मि. I have placed. किन्तु अहं मम हृदयं तस्मिन् वृक्षे स्थापितवान् अस्मि. Take me there quickly. शीघ्रं. There. So me is a karma padam there. So how, if you want aham, what is it for the karmam? Dvitiya vibhaktiyam. Mam. Mam tatra शीघ्रं नयतु. तस्याः इच्छां पूरयतु. पुनः वदतु. मां तत्र शीघ्रं what is it? नयतु. टेक् मी. मां तत्र शीघ्रं नयतु, तस्याः इच्छां पूरयतु. पूरयितुम्, in order to fulfill खलु, तत्तु तुमुन् प्रत्ययः. पूरयितुं. बहु सम्यक्, बहु सम्यक्. अग्रे राजश्री महोदय वा? समापयतु, कथां समापयतु, वदतु. In which way the monkey says, in that manner only the crocodile also does. यथा वानरः वदति तथा मकरः अपि करोति. सम्यक्. After reaching the bank, the monkey climbs the branch of the tree. नदी तटं प्राप्य वानरः वृक्षस्य branches वृक्षस्य शाखा climbs आरोहति. वृक्षस्य शाखाम् आरोहति. वृक्षस्य शाखाम् आरोहति. नदीतीरे प्राप्य वानरः वृक्षस्य शाखाम् आरोहति. इदानीं प्राप्नोति इति अहं किमपि प्राप्नोमि, तो this it will become karma padam. So nadi tatam prapya, nadi tiram prapya, dvitiya vibhaktya. Nadi tiram prapya. We want to use saptami because it is locative, but because it is we are using prapya, it becomes dvitiya vibhakti. There. Agre patatu. Samapayatu.
then he says, "O fool, the heart is a part of the body." Tadanantaram saha vadati, he murkha, हे मूर्ख संबोधन हे मूर्ख, कायः हृदयं कायस्य भागः अस्ति. सम्यक्. Does it exist separate from it? सः तस्य नो चेत् पृथक् भवति वा इति प्रष्टुं शक्नुमः. सः पृथक् भवति वा? From today, सः कायस्य पृथक् भवति वा? From today, we both are not friends. Idanim, from today's अद्य अद्यतः अद्य आरभ्य नो चेत् अद्य प्रभृति अद्य आरभ्य वयं द्विवचनम् आवाम् अद्य आरभ्य आवां मित्रं न भवेत्. आवां मित्रे न स्तः. मित्रे is it? न स्वः आवां खलु. आवां न आवां स्वः. You look at the moola vakyam. Avam is the karta. Avam, so we are. So avam swaha. Okay. Astu. Avam mitre na swaha. Mitre because friends, two friends. Two friends. Avam mitre na swaha. Samyak. Bahu samyak. Uttamam. We've gone over the class time. Sorry. Apologies. इदानीं शान्ति मन्त्रम् उक्त्वा समापयामः. किम अनन्तरं प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुवन्ति. प्रीति महोदय भवती वदति वा शान्ति मन्त्रम्? अस्तु. सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्. ओम शांति शांति शांतिः. हरिः ओम श्री गुरुभ्यो नमः. हरिः ओम. धन्यवादः. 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 केऽपि प्रश्नाः सन्ति वा? प्रष्टुम् इच्छन्ति वा? किमपि फीड्बैक् अस्ति वा? अहं बहु अधिकतया वदामि वा? बहु सम्यक् आसीत्. बहु सम्यक्. लाभदायकम् आसीत् वा तत् कथाम् अनुवादं कृत्वा? निश्चयेन. बहु. Yes, no. Actually, I have been little out of touch, so I need to revise a little. So that's why I'm struggling. Hopefully, I should be able to catch up. The only reason I'm not struggling is because I knew the katha before only. So don't worry. Chinta nasti. We come to class to learn, right? So the struggle should be there. If everything comes easily, what's the point of a class? No problem. Mama patihi asti. Sah Bollywood dialogue iti vadati. Kimapi anya prashnaha na santi chet idanim samapayamah punarmilamah. धन्यवादाः. धन्यवादः. सर्वे धन्यवादः. धन्यवादः.